ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवन्तो ष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते सन् प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 17 पाठः गतपाठः प्रवृत्तः। अस्मिन् 17 पाठे तत्र आदौ तावत् अणौ च संश्चङोः इति अष्टाध्याय्यां श्वयतेः सम्प्रसारणं वा इति अर्थपरकं यत् सूत्रं तस्य विकल्पात्मकं सम्प्रसारणं पुरस्कृत्य शिश्वाययिषति इति सम्प्रसारणाभावपक्षे शुशावयिषति इति च सम्प्रसारणपक्षे रूपाणि उक्तानि। ततः हुञ् धातोः अपि सम्प्रसारणमत्र सन्प्रकरणे अपि स्मारितं। तत्र हुस्सम्प्रसारणम् इति यत् पूर्वं पठितं जुहावयिषति इति तत्र रूपाणि अस्माभिः साधितानि। ततः णिच्च च आदेशो न स्यात् द्वित्वे कर्तव्ये इति यः नियमः पूर्वं पठितः तस्य नियमस्यापि अत्रापि प्रवृत्तिः प्रदर्शिता। स्फुरधातुम् आदाय ण्यन्तात् सन्नन्तस्य पुस्फारयिषति इति तत्र उदाहरणं दृष्टं। ततः अत्रैव न णिच्च च आदेशो न स्यात् द्वित्वे कर्तव्ये इत्यत्रैव क्षुधातोः अपि चुक्षावयिषति इति तत्र उदाहरणम् अस्माभिः दृष्टं। ततः अनन्तरं पूर्वं पठितस्य तत्र ओफ् प्युञ्जपरे इत्येतस्य सूत्रस्य अपि अस्माभिः यानि उदाहरणानि सम्भवन्ति तानि उदाहरणानि अत्र दृष्टानि। तत्र अभ्यासस्य इत्वम् अवरे पुयञ्जि परतः भवति अथवा क्रियते इति वयं जानीमः। नाम तस्य अर्थः अस्माभिः पूर्वं दृष्टः एव अस्ति। तत्र क्रमशः नाम पु यण् ज् इत्येतद् वर्णसम्बद्धं सर्वमपि उदाहरणं प्रकृते अपि ण्यन्तात् सन्नन्तस्य उच्यमानानि सन्ति ग्रन्थकारेण। तत्र विशिष्य अस्माभिः पूधातोः पिपावयिषति, भूधातोः बिभावयिषति, युधातोः युयावयिषति, रुधातोः रिरावयिषति इति इमानि रूपाणि दृष्टानि। किञ्च लूञ् छेदने इत्येतस्य धातोः रूपाणि वक्तुम् आरब्धानि। तत्र लटः रूपाणि सर्वाणि अपि उक्तानि। ण्यन्तात् सन्नन्तस्य लिलावयिष इति धातोः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थं प्रवृत्ता आसन्। तत्र ओह् पुयणिति हेतुमण्णिच् प्रक्रियायाम् इदं व्याख्यातामपि स्मार्यते। पिपावयिषति इत्यादि पू भू यु रु लू जु एभ्यः ण्यन्तेभ्यः सनि इति द्वित्वे कार्ये णावच आदेशनिषेधात् ओवर्णान्तानामेव द्वित्वे
अभ्यासो वर्णस्य इत्त्वम् इति भावः। जुः सौत्रो धातुः जुचङ्क्रम्य इत्यत्र उक्तः इति एते विशेषाः तत्र व्याख्यागताः। एतावत्पर्यन्तः च व्याख्यायाः भागः अस्माभिः गते पाठे पठितः। अयम् अस्माकं क्रमे सन् प्रकरणस्य प्रवृत्तः 17 पाठः आसीत्। अधुना तावत् अस्मत्क्रमे सन् प्रकरणस्यास्य 18 पाठः तत्र आरब्धो भवति। तत्र लूयछेदने इत्यस्मात् हण्यन्तात् सन्नन्तस्य रूपाणि वयं वदन्तः स्मः। लीलावयिष इति तत्र सन्नन्तः, हण्यन्तात् सन्नन्तः धातुः भवति। अस्य लटिरूपाणि उक्तानि, इदानीं लिटि वयं वदामः। 18 पाठस्य चापि आरम्भः अत्र भवति इत्युक्तमेव। लिटि लीलावयिषाञ्चकार, लीलावयिषाञ्चक्रतुः, लीलावयिषाञ्चक्रुः, लीलावयिषाञ्चकरथ, लीलावयिषाञ्चक्रथुः, लीलावयिषाञ्चक्र, लीलावयिषाञ्चकार, लीलावयिषाञ्चकर, लीलावयिषाञ्चकृव, लीलावयिषाञ्चकृम। भूलिटि लीलावयिषां बभूव, लीलावयिषां बभूवतुः, लीलावयिषां बभूवुः, लीलावयिषां बभूविथ, लीलावयिषां बभूवथुः, लीलावयिषां बभूव, लीलावयिषां बभूव, लीलावयिषां बभूविव, लीलावयिषां बभूविम। असिलिटि लीलावयिषामास, लीलावयिषामासतुः, लीलावयिषामासुः, लीलावयिषामासिथ, लीलावयिषामासथुः, लीलावयिषामास, लीलावयिषामास, लीलावयिषामासिव, लीलावयिषामासिम। लुटि लीलावयिषिता, लीलावयिषितारौ, लीलावयिषितारः, लीलावयिषितासि, लीलावयिषितास्थः, लीलावयिषितास्थ, लीलावयिषितास्मि, लीलावयिषितास्वः, लीलावयिषितास्मः। लृटि लीलावयिषिष्यति, लीलावयिषिष्यतः, लीलावयिषिष्यन्ति, लीलावयिषिष्यसि, लीलावयिषिष्यत्थः, लीलावयिषिष्यथ, लीलावयिषिष्यामि, लीलावयिषिष्यावः, लीलावयिषिष्यामः। लोटि लीलावयिषतु, लीलावयिषतात्, लीलावयिषतं, लीलावयिषत, लीलावयिषाणि, लीलावयिषाव, लीलावयिषा एवं लीलावयिषाव। लङि अलिलावयिषत्, अलिलावयिषताम्, अलिलावयिषन्, अलिलावयिषः, अलिलावयिषत्तम्, अलिलावयिषत, अलिलावयिषम्, अलिलावयिषाव, अलिलावयिषाम। विधिनिङि लीलावयिषेत्, लीलावयिषेतां, लीलावयिषेयुः, लीलावयिषेः, लीलावयिषेतं, लीलावयिषेत, लीलावयिषेयं, लीलावयिषेव, लीलावयिषेम। ततः आशीर्लिङ्गि लीलावयिष्यात्, लीलावयिष्यास्तां, लीलावयिष्यासुः, लीलावयिष्याः, लीलावयिष्यास्तं, लीलावयिष्यास्ता, लीलावयिष्यासं, लीलावयिष्यास्व, लीलावयिष्यास्म। लुङि अलिलावयिषीत्, अलिलावयिशिष्टाम्, अलिलावयिशिशुः, अलिलावयिषीः, अलिलावयिशिष्टम्, अलिलावयिशिष्ट, अलिलावयिशिषम्, अलिलावयिशिष्व, अलिलावयिशिष्म। लृङ्लकारे अलिलावयिशिष्यत्, अलिलावयिशिष्यताम्, अलिलावयिशिष्यन्, अलिलावयिशिष्यः, अलिलावयिशिष्यतम्, अलिलावयिशिष्यत, अलिलावयिशिष्यम्, अलिलावयिशिष्याव, अलिलावयिशिष्याम इति इमानि अत्र रूपाणि भवन्ति। अग्रे अवर्णपरे अवर्णपरे जपरे अभ्यासस्य इत्वस्य उदाहरणम् ओफ् पुयञ्जपरे इति सूत्रस्य तत्रापि ण्यन्तात् सन्नन्तस्य च इदम् उदाहरणं। जू धातुः
द्वित्वादीनि कार्याणि कृत्वा णिच्च च आदेशाः न द्वित्वे कृत इत्यादिकं सर्वं कृत्वा पूर्ववदेव जिजावयिषा इति धातुः अत्र भवति। अस्य मूले जिजावयिषति इति एकं रूपं दत्तं वर्तते। अत्र रूपाणि वदामः। लटि जिजावयिषति जिजावयिषतः जिजावयिषन्ति जिजावयिषसि जिजावयिषथः जिजावयिषथ जिजावयिषामि जिजावयिषावः जिजावयिषामः लिटि जिजावयिषाञ्चकार जिजावयिषाञ्चक्रतुः जिजावयिषाञ्चक्रुः जिजावयिषाञ्चकर्थ जिजावयिषाञ्चक्रतुः जिजावयिषाञ्चक्र जिजावयिषाञ्चकार जिजावयिषाञ्चकर जिजावयिषाञ्चकृव जिजावयिषाञ्चकृम भुविलिटि जिजावयिषां बभूव जिजावयिषां बभूवतुः जिजावयिषां बभूवुः जिजावयिषां बभूविथ जिजावयिषां बभूवथुः जिजावयिषां बभूवा जिजावयिषां बभूव जिजावयिषां बभूविव जिजावयिषां बभूविम असिलिटि जिजावयिषामासा जिजावयिषामासतुः जिजावयिषामासुः जिजावयिषामासिथ जिजावयिषामासथुः जिजावयिषामासा जिजावयिषामासा जिजावयिषामासिव जिजावयिषामासिम लुटि जिजावयिषिता जिजावयिषितारौ जिजावयिषितारः जिजावयिषितासि जिजावयिषितास्थः जिजावयिषितास्था जिजावयिषितास्मि जिजावयिषितास्वः जिजावयिषितास्मः। ततः लृट् लकारे जिजावयिषिष्यति जिजावयिषिष्यतः जिजावयिषिष्यन्ति जिजावयिषिष्यसि जिजावयिषिष्यथः जिजावयिषिष्यथ जिजावयिषिष्यामि जिजावयिषिष्यावः जिजावयिषिष्यामः लोटि जिजावयिषतु जिजावयिषतात् जिजावयिषतां जिजावयिषन्तु जिजावयिष जिजावयिषतात् जिजावयिषतं जिजावयिषत जिजावयिषाणि जिजावयिषाव जिजावयिषाम लृङि अजिजावयिषत् अजिजावयिषताम् अजिजावयिषन् अजिजावयिषः अजिजावयिषतम् अजिजावयिषत अजिजावयिषम् अजिजावयिषाव अजिजावयिषाम विधिलिङि जिजावयिषेत् जिजावयिषेतां जिजावयिषेयुः जिजावयिषेः जिजावयिषेतं जिजावयिषेत जिजावयिषेयं जिजावयिषेव जिजावयिषेम आशिलिङि जिजावयिष्यात् जिजावयिष्यास्तां जिजावयिष्यासुः जिजावयिष्याः जिजावयिष्यास्तं जिजावयिष्यास्त जिजावयिष्यासं जिजावयिष्यास्व जिजावयिष्यास्म लुङि अजिजावयिषीत् अजिजावयिशिष्टाम् अजिजावयिशिशुः अजिजावयिषीः अजिजावयिशिष्टम् अजिजावयिशिष्टा अजिजावयिशिषम् अजिजावयिशिष्व अजिजावयिशिष्म लृङि अजिजावयिशिष्यत् अजिजावयिशिष्यताम् अजिजावयिशिष्यन् अजिजावयिशिष्यः अजिजावयिशिष्यतम् अजिजावयिशिष्यत अजिजावयिशिष्यम् अजिजावयिशिष्याव अजिजावयिशिष्याम इति अत्र रूपाणि भवन्ति। ततः अग्रे इदानीम् ओः पुयञ्जपरे इति सूत्रगतं प्रत्युदाहरणं कथयन् नाम दलप्रयोजनं कथयन् अस्ति। कथयति पुयञ्जि इति किं नाम तत्र अवर्णपरे पवर्ग यञ्जकारे परे अभ्यासस्य तत्र उकारस्य इत्वं भवति इति खलु सूत्रार्थः। कथयति नुनावयिषति इति एवं खलु अत्र नु नु अथवा नु नाव इति नाम अभ्यासात् परतः नकारात् परतः अकारः वर्तते। अयं नकारः तु पवर्गेनान्तर्भवति यणिनान्तर्भवति किञ्च जकारोऽपि नास्ति। अतः अत्र अभ्यासस्य इत्वं न भवति, अन्यथा निनावयिषदिति अनिष्टं रूपं भवति स्म। अतः प्रकृते नुनावयिष इत्येव सन्नन्तः धातुः भवति।
अस्य धातोः लटि अधुना रूपाणि वदामः। तत्र लटि नुनावयिषति नुनावयिषतः नुनावयिषन्ति नुनावयिषसि नुनावयिषथः नुनावयिषथ नुनावयिषामि नुनावयिषावः नुनावयिषामः। लिटि नुनावयिषाञ्चकार नुनावयिषाञ्चक्रतुः नुनावयिषाञ्चक्रुः नुनावयिषाञ्चकर्थ नुनावयिषाञ्चक्रतुः नुनावयिषाञ्चक्र नुनावयिषाञ्चकार नुनावयिषाञ्चकर नुनावयिषाञ्चकृव नुनावयिषाञ्चकृम। भूलिटि नुनावयिषां बभूव नुनावयिषां बभूवतुः नुनावयिषां बभूवुः नुनावयिषां बभूविथ नुनावयिषां बभूवथुः नुनावयिषां बभूव नुनावयिषां बभूव नुनावयिषां बभूविव नुनावयिषां बभूविम। असिलिटि नुनावयिषामास नुनावयिषामासतुः नुनावयिषामासुः नुनावयिषामासिथ नुनावयिषामासथुः नुनावयिषामास नुनावयिषामास नुनावयिषामासिव नुनावयिषामासिम। लुटि नुनावयिषिता नुनावयिषितारौ नुनावयिषितारः नुनावयिषितासि नुनावयिषितास्थः नुनावयिषितास्थ नुनावयिषितास्मि नुनावयिषितास्मः नुनावयिषितास्मः। अत्र मूलधातुं तु वयं जानीमः एव, अणुस्तुतौ इति भवति। ततः ण्यन्तात् सन्नन्तः अयं प्रयोगः भवति। ततः लृट्लकारे नुनावयिषिष्यति नुनावयिषिष्यतः नुनावयिषिष्यन्ति नुनावयिषिष्यसि नुनावयिषिष्यथः नुनावयिषिष्यथ नुनावयिषिष्यामि नुनावयिषिष्यावः नुनावयिषिष्यामः। लोटि नुनावयिषतु नुनावयिषतात् नुनावयिषतां नुनावयिषन्तु नुनावयिष नुनावयिषतात् नुनावयिषतं नुनावयिषत नुनावयिषाणि नुनावयिषाव नुनावयिषाम। ततः लृट्लकारे अनुनावयिषत् अनुनावयिषताम् अनुनावयिषन् अनुनावयिषः अनुनावयिषतम् अनुनावयिषत अनुनावयिषम् अनुनावयिषाव अनुनावयिषाम। विधिलिङ्गि नुनावयिषेत् नुनावयिषेतां नुनावयिषेरन् नुनावयिषेः नुनावयिषेतं नुनावयिषेत नुनावयिषेयं नुनावयिषेव नुनावयिषेम। आशीर्लिङ्गि नुनावयिष्यात् नुनावयिष्यास्तां नुनावयिष्यासुः नुनावयिष्याः नुनावयिष्यास्तं नुनावयिष्यास्त नुनावयिष्यासं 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 नुनावयिष्यास्व नुनावयिष्यास्म। लुङ्लकारे अनुनावयिषीत् अनुनावयिशिष्टाम् अनुनावयिशिशुः अनुनावयिषीः अनुनावयिशिष्टम् अनुनावयिशिष्ट अनुनावयिशिषम् अनुनावयिशिष्व अनुनावयिशिष्म। लृङ्लकारे अनुनावयिशिष्यत् अनुनावयिशिष्यताम् अनुनावयिशिष्यन् अनुनावयिशिष्यः अनुनावयिशिष्यतम् अनुनावयिशिष्यत अनुनावयिशिष्यम् अनुनावयिशिष्य शिष्याव अनुनावयिशिष्याम। समीचीनम्। इदानीं मूले कथयति अपरे किं नाम पवर्ग यण जकारेषु कश्चन वर्णः परतः अपेक्षितः अभ्यासात् परतः नाम अभ्यासोकारात् परतः ततः अपि परतः अकारः अपेक्षितः। तत्र बुभूषति इत्यादौ इत्यत्र तु बु इति अभ्यासात् परतः पवर्गवर्णः अस्ति भकारः, परन्तु ततोपि परः अवर्णः नास्ति, अकारः नास्ति। तस्मात् परतः तु ऊकारः वर्तते इति कृत्वा प्रकृते ओः पुयञ्जपरे इत्यनेन सूत्रेण अभ्यासस्य इत्वन्न भवति, अन्यथा विभूषति इति किमपि अनिष्टं रूपं भवति स्म। भूधातोः सन्नन्तानि रूपाणि अस्माभिः पूर्वम् उक्तानि सन्ति, अतः पुनः नेह उच्यन्ते। ततः अग्रे कथयति, व्याख्याता कथयति, अथ
स्रवति शृणोति इति सूत्रं हेतुमण्णिच् प्रक्रियायां व्याख्यातं स्मारयति, नाम तस्य स्मारणं करोति। स्रवति शृणोति द्रवति प्रवति प्लवति च्यवधीनां वा इति सूत्रं पूर्वं पठितम् आसीत्। एवं खलु कथयति इति ईत्वं वा इति, नाम एतेन इत्वं विकल्पेन भवति। कस्य? तदेव ओफ् युञ्जपर इत्यनेन यद् कृतं तत् एतेषां धातूनां विकल्पेन भवति इति भावः। एवं खलु। अतः कथयति स्रवतीति त्वं वेति, मूले उक्तं खलु स्रवतीति, अस्तु। तर्हि सिस्रावयिषति, अस्य श्रावयति इत्यादीनि रूपाणि तु पूर्वं दृष्टानि एव। असुस्रुवत् इति असिस्रवत् इत्यादीनि चापि दृष्टानि। अधुना अण्यन्तात् सन्नन्ते अपि सा व्यवस्था भवत्येव। श्रावयितुम् इत्येतस्मिन् अर्थे प्रकृते सिस्रावयिष सुस्रावयिष इति उभयथा अपि तत्र रूपाणि भवन्ति। अतः अण्यन्तात् सन्नन्त प्रयोगः अयम् अत्र प्रथमतया उच्यमानः वर्तते। अत्र नाम ओफ् युञ्जपरे स्रवति शृणोति इति सूत्रस्य उत्वविकल्पस्य प्रयोगः अत्र अण्यन्तात् सनि प्रथमतया क्रियमाणः वर्तते। अतः रूपाणि वदामः। तत्र अभ्यासस्य इत्वपक्षे सिस्रावयिषति इति भवति। रूपाणि वदामः। सिस्रावयिषति सिस्रावयिषतः सिस्रावयिषन्ति, सिस्रावयिषसि सिस्रावयिषथः सिस्रावयिषथः, सिस्रावयिषामि सिस्रावयिषावः सिस्रावयिषामः। ततः लिटि सिस्रावयिषाञ्चकार सिस्रावयिषाञ्चक्रतुः सिस्रावयिषाञ्चक्रुः, सिस्रावयिषाञ्चकर्थ सिस्रावयिषाञ्चक्रतुः सिस्रावयिषाञ्चक्र, सिस्रावयिषाञ्चकार सिस्रावयिषाञ्चक्र सिस्रावयिषाञ्चक्रिव सिस्रावयिषाञ्चक्रिम। भुविलिटि सिस्रावयिषां बभूव सिस्रावयिषां बभूवतुः सिस्रावयिषां बभूवुः, सिस्रावयिषां बभूविथ सिस्रावयिषां बभूवथुः सिस्रावयिषां बभूव, सिस्रावयिषां बभूव सिस्रावयिषां बभूविव सिस्रावयिषां बभूविम। असिलिटि सिस्रावयिषामासा सिस्रावयिषामासतुः सिस्रावयिषामासुः, सिस्रावयिषामासिथ सिस्रावयिषामासथुः सिस्रावयिषामासा, सिस्रावयिषामासा सिस्रावयिषामासिव सिस्रावयिषामासिम। लुटि सिस्रावयिषिता सिस्रावयिषितारौ सिस्रावयिषितारः, सिस्रावयिषितासि सिस्रावयिषितास्थः सिस्रावयिषितास्थः, सिस्रावयिषितास्मि सिस्रावयिषितास्वः सिस्रावयिषितास्मः। लृटि सिस्रावयिषिष्यति सिस्रावयिषिष्यतः सिस्रावयिषिष्यन्ति, सिस्रावयिषिष्यसि सिस्रावयिषिष्यथः सिस्रावयिषिष्यथः, सिस्रावयिषिष्यामि सिस्रावयिषिष्यावः सिस्रावयिषिष्यामः। लोटि सिस्रावयिषतु सिस्रावयिषतात् सिस्रावयिषतां सिस्रावयिषन्तु, सिस्रावयिष सिस्रावयिषतात् सिस्रावयिषतं सिस्रावयिषता, सिस्रावयिषाणि सिस्रावयिषावाः नैव सिस्रावयिषाव सिस्रावयिषाम। लृङि असिस्रावयिषत् असिस्रावयिषताम् असिस्रावयिषन्, असिस्रावयिषः असिस्रावयिषतम् असिस्रावयिषता, असिस्रावयिषम् असिस्रावयिष असिस्रावयिषाव असिस्रावयिषाम। विधिलिङि सिस्रावयिषेत् सिस्रावयिषयतां सिस्रावयिषेयुः, सिस्रावयिषेः सिस्रावयिषयतं सिस्रावयिषेता, सिस्रावयिषेयं सिस्रावयिषेव सिस्रावयिषेम। आशीर्लिङि सिस्रावयिष्यात् सिस्रावयिष्यास्तां सिस्रावयिष्यासुः, सिस्रावयिष्याः सिस्रावयिष्यास्तं सिस्रावयिष्यास्ता, सिस्रावयिष्यासं सिस्रावयिष्यास्व सिस्रावयिष्यास्म। लुङि असिस्रावयिषीत् असिस्रावयिशिष्टाम् असिस्रावयिशिशुः, असिस्रावयिषीः असिस्रावयिशिष्टम् असिस्रावयिशिष्टा,
असिस्रावैशिषम् असिस्रावैशिष्व असिस्रावैशिष्म लृङि असिस्रावैशिष्यत् असिस्रावैशिष्यताम् असिस्रावैशिष्यन् असिस्रावैशिष्यः असिस्रावैशिष्यतम् असिस्रावैशिष्यता असिस्रावैशिष्यम् असिस्रावैशिष्याव असिस्रावैशिष्याम। समीचीनम्। इत्वा भावपक्षे उकारः तथैव तिष्ठति, अतः मूले उक्तं सुस्रावयिषतीत्यादि। तत्र रूपाणि कथयामः। लटि सुस्रावयिषति सुस्रावयिषतः सुस्रावयिषन्ति सुस्रावयिषसि सुस्रावयिषथः सुस्रावयिषथः सुस्रावयिषामि सुस्रावयिषावः सुस्रावयिषामः। ततः लिटि सुस्रावयिषाञ्चकार सुस्रावयिषाञ्चक्रतुः सुस्रावयिषाञ्चक्रुः सुस्रावयिषाञ्चकर्थ सुस्रावयिषाञ्चकृथुः सुस्रावयिषाञ्चकार चक्र उत्तमपुरुष वदामि सुस्रावयिषाञ्चकार सुस्रावयिषाञ्चकर सुस्रावयिषाञ्चकृव सुस्रावयिषाञ्चकृम भुविलिटि सुस्रावयिषां बभूव सुस्रावयिषां बभूवतुः सुस्रावयिषां बभूवुः सुस्रावयिषां बभूविथ सुस्रावयिषां बभूवथुः सुस्रावयिषां बभूव सुस्रावयिषां बभूव सुस्रावयिषां बभूविव सुस्रावयिषां बभूविम। असिलिटि सुस्रावयिषामास सुस्रावयिषामासतुः सुस्रावयिषामासुः सुस्रावयिषामासिथ सुस्रावयिषामासथुः सुस्रावयिषामास सुस्रावयिषामास सुस्रावयिषामासिव सुस्रावयिषामासिम मासिव मासिम। अस्तु। लुटि सुस्रावयिषिता सुस्रावयिषितारौ सुस्रावयिषितारः सुस्रावयिषितासि सुस्रावयिषितास्थः सुस्रावयिषितास्थ सुस्रावयिषितास्मि सुस्रावयिषितास्वः सुस्रावयिषितास्मः। ततः लृटि सुस्रावयिषिष्यति सुस्रावयिषिष्यतः सुस्रावयिषिष्यन्ति सुस्रावयिषिष्यसि सुस्रावयिषिष्यथः सुस्रावयिषिष्यथ सुस्रावयिषिष्यामि सुस्रावयिषिष्यावः सुस्रावयिषिष्यामः। लोटि सुस्रावयिषतु सुस्रावयिषतात् सुस्रावयिषतां सुस्रावयिषन्तु सुस्रावयिष सुस्रावयिषतात् सुस्रावयिषतं सुस्रावयिषता सुस्रावयिषाणि सुस्रावयिषाव सुस्रावयिषाम। लुङि असुस्रावयिषत् असुस्रावयिषतात् ताम् क्षन्तव्यः लङ्लकारः असुस्रावयिषत् असुस्रावयिषतात् क्षन्तव्यः द्विवचने असुस्रावयिषताम् असुस्रावयिषन् असुस्रावयिषः असुस्रावयिषतम् असुस्रावयिषत असुस्रावयिषम् असुस्रावयिषाव असुस्रावयिषाम। विधिलिङि सुस्रावयिषेत् सुस्रावयिषेतां सुस्रावयिषेयुः सुस्रावयिषेः सुस्रावयिषेतं सुस्रावयिषेत सुस्रावयिषेयं सुस्रावयिषेव सुस्रावयिषेम। आशीलिङि सुस्रावयिष्यात् सुस्रावयिष्यास्तां सुस्रावयिष्यासुः सुस्रावयिष्याः सुस्रावयिष्यास्तं सुस्रावयिष्यास्त सुस्रावयिष्यासं सुस्रावयिष्यास्व सुस्रावयिष्यास्म। लुङि असुस्रावयिषीत् असुस्रावयिशिष्टाम् असुस्रावयिषिषुः असुस्रावयिषीः असुस्रावयिशिष्टम् असुस्रावयिशिष्ट असुस्रावयिषिषम् असुस्रावयिषिष्व असुस्रावयिषिष्म। लृङ्लकारे असुस्रावयिषिष्यत् असुस्रावयिषिष्यताम् असुस्रावयिषिष्यन् असुस्रावयिषिष्यः असुस्रावयिषिष्यतम् असुस्रावयिषिष्यत असुस्रावयिषिष्यम् असुस्रावयिषिष्याव असुस्रावयिषिष्याम असुस्रावयिषिष्याम। सम्यक्। आम्। ततः अग्रे किं कथयति? अपरे इत्येव शुश्रूषते इति। नाम स्रवति शृणोति इत्यत्र शृणोति श्रुधातुः अपि पठितः खलु, तत्रापि अभ्यासोकारात् परतः नाम अपरकत्वं तु अपेक्षितमेव।
अत्र तु अभ्यासात् उकारात् परतः उकारः शु उ इति ऊकारः एव श्रूयते। एवं खलु। मध्ये अत्र वर्णव्यवधानं तु सह्यम्, अन्यथा वैयर्थ्यं स्यात्, नाम व्यञ्जनव्यवधानं तु सह्यम्, अन्यथा सूत्रारम्भः अनर्थकः स्यात् इति स्पष्टता अस्माभिः पूर्वं प्राप्ता अस्ति एव। अस्तु, ततः इदानीं प्रकृते अस्य रूपाणि कथयामः। आम्, अत्र कथम् आत्मनेपदम् इति कथयति। तत्र सूत्रम् आत्मनेपदप्रकरणे पठिष्यते। ज्ञाशु स्मृशान् सनः इत्यात्मनेपदम्। एतेन आत्मनेपदत्वं भवति, नाम ज्ञाशु स्मृदृश एतेभ्यः सन् प्रत्ययः विहितः, तर्हि सन्नन्तात् आत्मनेपदप्रत्ययविधानं भवति इति भावः। रूपाणि कथयामः। शुश्रूषा इति अध्यनगमांसनि इत्यादि दीर्घं सर्वं कृत्वा सन्नन्तः धातुः भवति, अस्य लटि। शुश्रूषते, शुश्रूषेते, शुश्रूषन्ते, शुश्रूषसे, शुश्रूषेथे, शुश्रूषध्वे, शुश्रूषे, शुश्रूषावहे, शुश्रूषामहे। लिटि शुश्रूषान् चक्रे, शुश्रूषान् चक्राते, शुश्रूषान् चक्रिरे, शुश्रूषान् चकृषे, शुश्रूषान् चक्राथे, शुश्रूषान् चक्रिड्वे, शुश्रूषान् चक्रे, शुश्रूषान् चक्रिवहे, शुश्रूषान् चक्रिमहे। भुविलिटि शुश्रूषां बभूव, शुश्रूषां बभूवतुः, शुश्रूषां बभूवुः, शुश्रूषां बभूविथ, शुश्रूषां बभूवतुः, शुश्रूषां बभूव, शुश्रूषां बभूव, शुश्रूषां बभूविव, शुश्रूषां बभूविम। असिरिटि शुश्रूषामास, शुश्रूषामासतुः, शुश्रूषामासुः, शुश्रूषामासिथ, शुश्रूषामासथुः, शुश्रूषामास। एवं सम्यक् एव, उत्तमपुरुषे। शुश्रूषामास, शुश्रूषामासिव, शुश्रूषामासिम। लुटि शुश्रूषिता, शुश्रूषितारौ, शुश्रूषितारः, शुश्रूषितासे, शुश्रूषितासाथे, शुश्रूषिताध्वे, शुश्रूषिताहे, शुश्रूषितास्वहे, शुश्रूषितास्महे। लृटि शुश्रूषिष्यते, शुश्रूषिष्येते, शुश्रूषिष्यन्ते, शुश्रूषिष्यसे, शुश्रूषिष्येथे, शुश्रूषिष्यध्वे, शुश्रूषिष्ये, शुश्रूषिष्यावहे, शुश्रूषिष्यामहे। ततः लोटि शुश्रूषतां, शुश्रूषेतां, शुश्रूषन्तां, शुश्रूषस्व, शुश्रूषेथां, शुश्रूषध्वं, शुश्रूषै, शुश्रूषावहै, शुश्रूषामहै। समीचीनं। ततः लङि अशुश्रूषता, अशुश्रूषेताम्, अशुश्रूषन्त, अशुश्रूषथाः, अशुश्रूषेथाम्, अशुश्रूषध्वम्, अशुश्रूषे, अशुश्रूषावहि, अशुश्रूषामहि। विधिलिङ्गलकारे शुश्रूषेत, शुश्रूषेयातां, शुश्रूषेरन्, शुश्रूषेथाः, शुश्रूषेयाथां, शुश्रूषेध्वम्, शुश्रूषेय, शुश्रूषेवहि, शुश्रूषेमहि। आशीलिङ्गि शुश्रूषिशिष्ट, शुश्रूषिषीयास्तां, शुश्रूषिषीरन्, शुश्रूषिशिष्ठाः, शुश्रूषिषीयास्थां, शुश्रूषिषीध्वम्, शुश्रूषिषीय, शुश्रूषिषीवहि, शुश्रूषिषीमहि। ततः लुङि अशुश्रूषिष्ट, अशुश्रूषिषाताम्, अशुश्रूषिषत, अशुश्रूषिष्ठाः, अशुश्रूषिषाथाम्, अशुश्रूषिध्वम्, अशुश्रूषिषि, अशुश्रूषिष्वहि, अशुश्रूषिष्महि। लृङ्लकारे अशुश्रूषिष्यत, अशुश्रूषिष्येताम्, अशुश्रूषिष्यन्त, अशुश्रूषिष्यथाः, अशुश्रूषिष्येथाम्, अशुश्रूषिष्यध्वम्, अशुश्रूषिष्ये, अशुश्रूषिष्यावहि, अशुश्रूषिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। इदानीम् अग्रे पूर्वं
विशेषनियमं स्मरद्भिः अस्माभिः यत् सूत्रं पठितं तत् सूत्रं मूले अधुना पठ्यमानं वर्तते। षत्वसम्बद्धं सूत्रं भवति। अस्य रूपाणि वयं कथयामः। अस्य अर्थम् आदौ जानीमः। ततः अत्र कानि क्रियापदानि उदाहरणत्वेन सम्भवन्ति इत्यपि पश्यामः वयम्। तत्र सूत्रं भवति एवं: स्तौतिण्योरेव षण्यभ्यासात् इति। तत्र स्तौतिण्योः इति षष्ठीविभक्तेः द्विवचनान्तं पदं भवति। प्रकृते द्वितीयं पदं पश्यामः। एव इति अव्ययपदं भवति। अभ्यासात् इति पञ्चम्यन्तं पदं भवति। पञ्चमी विभक्तेः एकवचनान्तं भवति। सम्यक्। तत्र परन्तु एवं ततः पूर्वमपि एकं पदमस्ति खलु, तन्न मया पठितं। षणि, स्तौतिण्योः एव षणि अभ्यासात् इति। सम्यक्। अस्तु। तत्र व्याख्याता कथयति षणीति कृतषत्वस्य सनोग्रहणम् इति। नाम यदा सनः सकारस्य षत्वं भवति तादृशः सन् अत्र षणि इत्यनेन गृहीतः वर्तते इति भावः। ततः कथयति अपदान्तस्य मूर्धन्यः इत्यधिकृतम् इणुकोः इति च कथयति। तत्र कुग्रहणं निवर्तते असम्भवात्। नाम कुग्रहणम् अत्र न सम्भवति। तद् उदाहरणेषु स्फुटता भविष्यति। कथयति अणिग्रहणेन तदन्तग्रहणं, प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति न्यायेन। सहे साडस्सः इत्यतः सः इति षष्ठ्यन्तमनुवर्तते। तदाह अभ्यासेण इत्यादि सूत्रार्थः पठनीयः। अभ्यास इणः परस्य, नाम अभ्यासस्य इणः अभ्यासेण, तस्मात् अभ्यासेणः एवं खलु। कथयति अभ्यासेणः परस्य स्तौतिण्यन्तयोरेव सस्य शः एवं खलु। स्तौतिश्च अणिश्च इति उक्तं खलु। अभ्यास इणः परस्य स्तौतिण्यन्तयोः एव, नाम स्तु इति धातोः अपि च ण्यन्तः कश्चन धातुः यदि तस्य एव सस्य शः स्यात् शभूते सनि नान्यस्य, शभूते सनि परतः, अन्यस्य तु कस्यचित् न भवति इति भावः। व्याख्याता कथयति शभूते इति सकारं प्राप्ते सनीत्यर्थः इति। नान्यत्रेति कथयति अभ्यासेण परस्य च चेत् सस्य अभ्यासेण परः चेत् सस्य षत्वं तर्हि स्तौतिण्यन्तयोः एव इत्यर्थः। सम्यक्। कथयति न च आदेशप्रत्यययोः इत्येव सिद्धे आरम्भसामर्थ्यादेव नियमलाभात् एवकारो व्यर्थ इति शङ्क्यम्। षणि एव इति नियमनिरसनार्थत्वात्। षण्येव इति नियमे सति तुष्टाव इत्यत्र षत्व अनापत्तेः इति। स्तौतेरुदाहरति एवं, नाम एवग्रहणं सूत्रे कर्तव्यमेव, तस्य अपेक्षा अस्ति इति व्याख्यात्रा स्पष्टतार्थं मूले अनुक्तोऽपि विचारः अत्र काथितः इति भावः। समीचीनम्। आम्, अत्र उदाहरणं प्रस्तूयते। तुष्टूषति, तत्र स्तौति, स्तुतः, स्तुवन्ति इति पूर्वं धातुः पठितः खलु अदादौ प्रायः। आम्, तत्र स्तोतुमिच्छति इत्येतस्मिन् अर्थे स्तु सन् अज्झनगमांसन् इत्यनेन दीर्घः स्तु सन् स्तु स्तु स शर्पूर्वाः खयः तु स्तु स
अभ्यासह्रस्वः तु स्तू सा तुस्तूसा। सम्यक् अभ्यासे अत्र इण वर्तते, अतः अभ्यासोत्तरखण्डस्य सकारस्य षत्वम् अत्र भवति। षत्वं जायते चेत् ष्टुत्वमपि भवति, तकारस्य टकारोऽपि भवति। तुष्टू सा, सनः सकारस्य षत्वं वस्तुतः आदौ साधनीयं, यतः षकारः परतः लभ्येत, तदैव अत्र अभ्यासोत्तरखण्डस्य सकारस्य षत्वं शक्यं नान्यथा। एवं खलु। अतः तुष्टूषा इति धातुः अत्र सिद्धः भवति। व्याख्याता तदेव कथयन्नस्ति, अध्यनगमामिति दीर्घः ण्यन्तस्य उदाहरिष्यन्नाः द्युतीति उत्वमिति। द्युति इति तु पश्चात्, परन्तु ण्यन्तस्य उदाहरिष्यन्नाः इत्यतः तु अग्रे ण्यन्तस्य चर्चा भविष्यति। आदौ अत्र स्तु इति धातोः ण्यन्तः यः धातुः लब्धः क्षन्तव्यः, सन्नन्तः यः धातुः तुष्टूषा इति लब्धः वर्तते, तस्य रूपाणि कथयामः। तत्र तुष्टूषति, तुष्टूषतः, तुष्टूषन्ति, तुष्टूषसि, तुष्टूषथः, तुष्टूषथः, तुष्टूषामि, तुष्टूषावः, तुष्टूषामः। लिटि तुष्टूषाञ्चकार, तुष्टूषाञ्चक्रतुः, तुष्टूषाञ्चक्रुः, तुष्टूषाञ्चकर्थ, तुष्टूषाञ्चक्रतुः, तुष्टूषाञ्चक्र, तुष्टूषाञ्चकार, तुष्टूषाञ्चकृव, तुष्टूषाञ्चकृम। भुविलिटि तुष्टूषां बभूव, तुष्टूषां बभूवतुः, तुष्टूषां बभूवुः, तुष्टूषां बभूविथ, तुष्टूषां बभूवथुः, तुष्टूषां बभूव, तुष्टूषां बभूव, तुष्टूषां बभूविव, तुष्टूषां बभूविम। असिलिटि तुष्टूषामास, तुष्टूषामासतुः, तुष्टूषामासुः, तुष्टूषामासिथ, तुष्टूषामासथुः, तुष्टूषामास, तुष्टूषामास, तुष्टूषामासिव, तुष्टूषामासिम। ततः लुटि तुष्टूषिता, तुष्टूषितारौ, तुष्टूषितारः, तुष्टूषितासि, तुष्टूषितास्तः, तुष्टूषितास्थ, तुष्टूषितास्मि, तुष्टूषितास्वः, तुष्टूषितास्मः। तदनन्तरं लृटि तुष्टूषिष्यति, तुष्टूषिष्यतः, तुष्टूषिष्यन्ति, तुष्टूषिष्यसि, तुष्टूषिष्यथः, तुष्टूषिष्यथः, तुष्टूषिष्यामि, तुष्टूषिष्यावः, तुष्टूषिष्यामः। लोटि तुष्टूषतु, तुष्टूषतात्, तुष्टूषतां, तुष्टूषन्तु, तुष्टूष, तुष्टूषतात्, तुष्टूषतं, तुष्टूषत, तुष्टूषाणि, तुष्टूषाव, तुष्टूषाम। लङि अतुष्टूषत्, अतुष्टूषताम्, अतुष्टूषन्, अतुष्टूषः, अतुष्टूषतम्, अतुष्टूषत, अतुष्टूषम्, अतुष्टूषाव, अतुष्टूषाम। विधिलिङि तुष्टूषेत्, तुष्टूषेतां, तुष्टूषेयुः, तुष्टूषेः, तुष्टूषेतं, तुष्टूषेत, तुष्टूषेयं, तुष्टूषेव, तुष्टूषेम। आशीर्लिङि तुष्टूष्यात्, तुष्टूष्यास्तां, तुष्टूष्यासुः, तुष्टूष्याः, तुष्टूष्यास्तं, तुष्टूष्यास्त, तुष्टूष्यासं, तुष्टूष्यास्व, तुष्टूष्यास्म। समीचीनं। ततः अग्रे भवति लुङ् लकारः। अतुष्टूषीत्, अतुष्टूषिष्टाम्, अतुष्टूषिषुः, अतुष्टूषीः, अतुष्टूषिष्टम्, अतुष्टूषिष्ट, अतुष्टूषिषम्, अतुष्टूषिष्व, अतुष्टूषिष्म। लृङ् लकारे भवति अतुष्टूषिष्यत्, अतुष्टूषिष्यताम्, अतुष्टूषिष्यन्, अतुष्टूषिष्यः, अतुष्टूषिष्यतम्, अतुष्टूषिष्यत, अतुष्टूषिष्यम्, अतुष्टूषिष्याव, अतुष्टूषिष्याम। ततः एवम् इदानीं ण्यन्तस्य विषये उच्यमानं वर्तते। तदेव कथयति व्याख्याता ण्यन्तस्योदाहरिष्यन्नाः द्युतीति मूले द्युतिस्वाप्योः इत्युत्वं सुष्वापयिषति। तत्र द्युतिस्वाप्योः सम्प्रसारणम्
इत्यनेन वकारस्य सम्प्रसारणरूपः उकारः भवति इति भावः। रूपं किमस्ति? सुष्वापयिषति। स्वपधातु इष्वप् स्वप्ने इति धातुः अत्र स्वीकृतः वर्तते। कथयति? वकारस्य सम्प्रसारणम् उकारः इत्यर्थः इति। तदनन्तरं कथयति? सुष्वापयिषति। कथयति? स्वपेरणौ, एवं खलु? स्वप् औ स्वप् इ उपधा वृद्धौ स्वापि इत्यस्मात् सनि इति स्वापि स स्वापि इस नाम सनः इति वकारस्य सम्प्रसारणे पूर्वरूपे आम् सुप इत्यस्य द्वित्वे, एवं खलु? आम् वस्तुतः प्रकृते किम् उक्तवान्? स्वपेरणौ उपधः वृद्धौ स्वापि इत्यस्मात् सन् इति वकारस्य सम्प्रसारणे पूर्वरूपे सुपः द्वित्वे कर्तव्ये। वस्तुतः अभ्यासस्य एव खलु सम्प्रसारणमुच्यते। अतः द्वित्वम् आदौ कर्तव्यं, ततः परं खलु अत्र अभ्यासः लप्स्यते। अतः व्याख्यातुः एषा पङ्क्तिः नितान्तम् अस्माभिः चिन्तनीया इति अहं भावयामि। मया यदि सम्यक् नोच्यमानं स्यात् तर्हि भवन्तः परिष्कुर्वन्तु। यदि द्वित्वं यदा भविष्यति ततः परं खलु तत्र अभ्यासः लप्स्यते वा न वा? अतः सम्प्रसारणे तदेव प्रकृते स्वप इ स्वापि इ स्वापि स्वापि इस सम्प्रसारणम्, एवं खलु? सम्प्रसारणे सति अभ्यासस्य सम्प्रसारणं भविष्यति। स्वापि स्वापि इस इति सम्यक् अभ्याससम्प्रसारणं हलादिशेषश्च सुस्वाप इस। इदानीं स्तौत्रिण्योरेव षण्यभ्यासात् किमुक्तम्? अभ्यासेण परस्य स्तौतिण्यन्तयोः एव सस्य शः स्यात् शभूते सनि नान्यस्य इति। अतः सुस्वापयिष नैव सुष्वापयिष इति सन्नन्तः धातुः भवति। अतः लटि अत्र सुस्वापयिषति सुस्वापयिषतः सुस्वापयिषन्ति सुस्वापयिषसि सुस्वापयिषथः सुस्वापयिषतः सुस्वापयिषामि सुस्वापयिषावः सुस्वापयिषामः। तदनन्तरं लिटि सुस्वापयिषाञ्चकार सुस्वापयिषाञ्चक्रतुः सुस्वापयिषाञ्चक्रुः सुस्वापयिषाञ्चकर्थः सुस्वापयिषाञ्चक्रतुः सुस्वापयिषाञ्चक्र सुष्वापयिषाञ्चकार सुष्वापयिषाञ्चकर सुष्वापयिषाञ्चकृब सुष्वापयिषाञ्चकृम। भुविलिटि सुष्वापयिषां बभूव सुष्वापयिषां बभूवतुः सुष्वापयिषां बभूवुः सुष्वापयिषां बभूविथ सुष्वापयिषां बभूवथुः सुष्वापयिषां बभूव सुष्वापयिषां बभूव सुष्वापयिषां बभूविव सुष्वापयिषां बभूविम। असिलिटि सुष्वापयिषामासा सुष्वापयिषामासतुः सुष्वापयिषामासुः सुष्वापयिषामासिथ सुष्वापयिषामासथुः सुष्वापयिषामासा सुष्वापयिषामासा सुष्वापयिषामासिव सुष्वापयिषामासिम। लुटि सुष्वापयिषिता सुष्वापयिषितारौ सुष्वापयिषितारः सुष्वापयिषितासि सुष्वापयिषितास्थः सुष्वापयिषितास्था सुष्वापयिषितास्मि सुष्वापयिषितास्वः सुष्वापयिषितास्मः। ततः लृटि सुष्वापयिषिष्यति सुष्वापयिषिष्यतः सुष्वापयिषिष्यन्ति सुष्वापयिषिष्यसि सुष्वापयिषिष्यथः सुष्वापयिषिष्यथ सुष्वापयिषिष्यामि सुष्वापयिषिष्यावः सुष्वापयिषिष्यामः। ततः लोटि सुष्वापयिषतु सुष्वापयिषतः सुष्वापयिषतु सुष्वापयिषतात सुष्वापयिषतं सुष्वापयिषतां सुष्वापयिषताम्
ईशन्तु सुष्वापयिष सुष्वापयिषत्तात् सुष्वापयिषत्तं सुष्वापयिषत सुष्वापयिषाणि सुष्वापयिषाव सुष्वापयिषाम लृङि असुष्वापयिषत् असुष्वापयिषत्तात् नैव असुष्वापयिषताम् असुष्वापयिषत् ईषन् बहुवचने असुष्वापयिषन् ततः असुष्वापयिषः असुष्वापयिषतम् असुष्वापयिषत असुष्वापयिषम् असुष्वापयिषाव असुष्वापयिषाम विधिनिः सुष्वापयिषेत् सुष्वापयिषेतां सुष्वापयिषेयुः सुष्वापयिषेः सुष्वापयिषेतं सुष्वापयिषेत सुष्वापयिषेयं सुष्वापयिषेव सुष्वापयिषेम आशीर्णि सुष्वापयिष्यात् सुष्वापयिष्यास्तां सुष्वापयिष्यासुः सुष्वापयिष्याः सुष्वापयिष्यास्तं सुष्वापयिष्यास्ता सुष्वापयिष्यासं सुष्वापयिष्यास्व सुष्वापयिष्यास्म ततः लुङि असुष्वापयिषीत् असुष्वापयिशिष्टाम् असुष्वापयिशिशुः असुष्वापयिषीः असुष्वापयिशिष्टम् असुष्वापयिशिष्टा असुष्वापयिशिषी नैव असुष्वापयिशिषम् असुष्वापयिशिष्व असुष्वापयिशिष्म लृङ्लकारे असुष्वापयिशिष्यत् असुष्वापयिशिष्यताम् असुष्वापयिशिष्यन् असुष्वापयिशिष्यः असुष्वापयिशिष्यतम् असुष्वापयिशिष्यत असुष्वापयिशिष्यम् असुष्वापयिशिष्याव असुष्वापयिशिष्याम समीचीनम् अग्रे सिषाधयिषति इति ण्यन्तस्य सस्य शः स्यात् इणः परस्य तदेव स्तौति ण्यन्तयोः एव सस्य शः स्यात् शभूते सनि नान्यस्य इत्युक्तं खलु अतः प्रकृते इतोपि एकम् उदाहरणं कथयति सिषाधयिषति व्याख्याता कथयति अत्रापि ण्यन्तत्वात् अभ्यासेन परस्य सस्य श इति भावः कः धातुः साधसंसिद्धौ पूर्वं पठितः खलु तस्य साध णिच् ण्यन्तात् सनि साध इ इसा षत्वं साध इ ईश नाम सनः षत्वम् अत्र तदेव ण्यन्तस्य अभ्यासात् परतः विद्यमानस्य नाम अभ्यासोत्तरखण्डस्य सकारस्य षत्वे सति सिसाधयिष एवं खलु ण्यन्तात् सन्नन्तः अयं प्रयोगः वर्तते साधयितुम् इच्छति एवं खलु तत्र अण्यन्तावस्था तु साध्नोति एवं खलु नाम अयं धातुः साधसंसिद्धौ इति श्नुविकरणः खलु स्वादिगणे पठितत्वात् साध्नोति साध्नुतः इत्यादीनि रूपाणि भवन्ति अतः ण्यन्तात् सन्नन्तः अयं प्रयोगः सिषाधयिषति नाम साधयितुम् इच्छति इति अस्तु तत्र लटि सिषाधयिषति सिषाधयिषतः सिषाधयिषन्ति सिषाधयिषसि सिषाधयिषथः सिषाधयिषथः सिषाधयिषामि सिषाधयिषावः सिषाधयिषामः लिटि सिषाधयिषाञ्चकार सिषाधयिषाञ्चक्रतुः सिषाधयिषाञ्चक्रुः सिषाधयिषाञ्चकर्थ सिषाधयिषाञ्चक्रतुः सिषाधयिषाञ्चक्र सिषाधयिषाञ्चकार सिषाधयिषाञ्चकर सिषाधयिषाञ्चक्रिव सिषाधयिषाञ्चक्रिम बहुलिटि सिषाधयिषां बभूव सिषाधयिषां बभूवतुः सिषाधयिषां बभूवुः सिषाधयिषां बभूविथ सिषाधयिषां बभूवथुः सिषाधयिषां बभूव सिषाधयिषां बभूव सिषाधयिषां बभूविव सिषाधयिषां बभूविम असिलिटि सिषाधयिषामास सिषाधयिषामासतुः सिषाधयिषामासुः सिषाधयिषामासिथ सिषाधयिषामासथुः सिषाधयिषामास
सिषाध येषा मासा सिषाध येषा मासिव सिषाध येषा मासिम लुटि सिषाध येषिता सिषाध येषितारो सिषाध येषितारः सिषाध येषितासि सिषाध येषितास्तः सिषाध येषितास्था सिषाध येषितास्मि सिषाध येषितास्वः सिषाध येषितास्मः लृटि सिषाध येषिष्यति सिषाध येषिष्यतः सिषाध येषिष्यन्ति सिषाध येषिष्यसि सिषाध येषिष्यथः सिषाध येषिष्यथ सिषाध येषिष्यामि सिषाध येषिष्यावः सिषाध येषिष्यामः लोटि सिषाध येषतु सिषाध येषतात् सिषाध येषतां सिषाध येषन्तु सिषाध येष सिषाध येषतं सिषाध येष तातङ्गः पक्षे सिषाध ईशितात् सिषाध येषता पुनः वदामि मध्यमपुरुषे सिषाध येषता नैव सिषाध येष सिषाध येषतात् सिषाध येषतं सिषाध येषता सिषाध सिषाध येषाणि सिषाध येषाव सिषाध येषाम् अग्रे लङ्लकारः असिषाध येषत् असिषाध येषताम् असिषाध येषन् असिषाध येषः असिषाध येषतम् असिषाध येषता असिषाध येषम् असिषाध येषाव असिषाध येषाम विधिनी सिषाध येषेत् सिषाध येषेतां सिषाध येषेयुः सिषाधैषेः सिषाधैषेतं सिषाधैषेता सिषाधैषेयं सिषाधैषेव सिषाधैषेम आशीलिङ्गि सिषाधयिष्यात् सिषाधयिष्यास्तां सिषाधयिष्यासुः सिषाधयिष्याः सिषाधयिष्यास्तं सिषाधयिष्यास्त सिषाधयिष्यासं सिषाधयिष्यास्व सिषाधयिष्यास्म ततः लुङ्लकारे असिषाधयिषीत् असिषाधयिशिष्टाम् असिषाधयिशिशुः असिषाधयिषीः असिषाधयिशिष्टम् असिषाधयिशिष्टा शिशम असिषाधयिशिष्व असिषाधयिशिष्म लृङ्लकारे असिषाधयिशिष्यत् असिषाधयिशिष्यताम् असिषाधयिशिष्यन् असिषाधयिशिष्यः असिषाधयिशिष्यतम् असिषाधयिशिष्यता असिषाधयिशिष्यम् असिषाधयिशिष्याव असिषाधयिशिष्याम समीचीनम् इदानीमग्रे प्रत्युदाहरणचर्चा जायमाना अस्ति दलप्रयोजनं स्तौतिण्योः किं सिसिक्षति इति कथयति सेक्तुमिच्छति इत्यर्थः एवं खलु शिचक्षरणे तुदादिगणे पूर्वधातुः पठितः खलु तद्विषये इदमुच्यमानमस्ति अत्र स्तौतिः नास्ति ण्यन्तोऽपि धातुः नास्ति कथयति सेक्तुमिच्छति इत्यर्थः अग्रे कथयति सिच धातोः सन् सिच् स हलन्ताचति कित्वान्न लघुपदगुणः एवं खलु सि स सि नैव सिच् सिच् स सि सिच् स शोपदेशः धातु धात्वादेशः सः इति भवति कथयति अभ्यासेण परस्य सस्य चेत् षत्वं तर्हि स्तौतिण्योरेव इति नियमात् न शः इति नियमात् प्रकृते षत्वं न भवति इति भावः एवं खलु अतः सिसिच् स ततः चोः को इत्यनेन कुत्वं भवति सिसिक् स सिसिक्ष इति जायते सम्यक् अस्य प्रत्युदाहरणस्य नाम दलप्रयोजनस्य सिसिक्ष इति सन्नन्तस्य च धातोः रूपाणि वयम् अग्रिमे पाठे पठिष्यामः अद्यतनपाठः तावत् अत्रैव उपसंह्रियते मङ्गलं कुर्मः श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं
तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्थे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते सन् प्रकरणस्यास्य अस्माकं क्रमे एषः 18 पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।